जय हर नमः पार्वतीपतये हर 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 महादेव। श्रीशैल महाक्षेत्रंलो प्रति सोमवारं निर्वहिंचे सहस्त्र दीपार्चन कैंकर्यमु मरी कासेपट्लो प्रारंभमवुतुन्नदि। వివిధ మాధ్యమాల ద్వారా ఈ యొక్క సహస్త్ర దీపార్చన కైంకర్యమును వీక్షిస్తున్న సమస్త శివభక్తులందరికీ కూడా శ్రీ భ్రమర మల్లీశుల శుభాశీస్సులు ఎల్లప్పుడూ ఉండాలని కోరుకుంటూ ఈ వారోత్సవంలో భాగంగా నిర్వహించే ఈ సోమవారం సాయంకాలం నిర్వహించే ఈ సహస్త్ర దీపార్చన కైంకర్యాన్ని ప్రారంభిస్తున్నాం। ఓం నమశివాయ। ओम पंचाननदनोद्भूतान् पंचाक्षरमनोपमान् पंचसूत्रकृतो वंदे पंचाचार्यान् जगद्गुरून् अनुरागानन्दयुक्ताय शिष्यवात्सल्यमूर्तये चंद्रशेखर शिवाचार्यं सद्गुरुं प्रणमाम्यहं। यशिवो नाम रूपाभ्यां या देवी सर्वमंगला तयो संस्मरणात् पुंसां सर्वतो जयमंगलम्। देवीं वाचमजनयं तदेवास्तां विश्वरूपापजवापदन्ते सानो मन्द्रे चमोर्जं दहनाधे निर्वागस्मानुपसुष्टुदैतु अयं मुहूर्तशुभमुहूर्तो अस्तु। आचम्या हस्तं प्रक्षाल्या शम्भवे जमजो भवे च स्वाहा शङ्कराय चमयस्कराय च स्वाहा शिवाय च जगतराय च स्वाहा अप उपस्पृशा। ओं शिव शिव उत्तिष्ठन्तु भूतपिशाचाः सर्वे ते भूमिभारगाः एतेषां विरोधेना ब्रह्मकर्मसमारभे। ॐ भूः ॐ भुवः ॐ शुभः ॐ महः ॐ जनः ॐ तपः ॐ सत्यम्। आपो ज्योतिरसामृतं ब्रह्म भूर्भुवस्वरो आगमार्थं तु देवानां गमनार्थं तु रक्षतां कुर्वे घण्टारं भक्त्या देवताह्वानलाञ्छनम् तिगण्ठानादं कृत्वा कुसुमाक्षतान् गृहीत्वा श्रीपरमेश्वरमुद्दिश्य श्रीपरमेश्वरप्रीत्यर्थम् ॐ महाशम्भोराज्ञया प्रवर्तमानस्य अद्य ब्राह्मणः द्वितीयवरार्ते श्वेतवराहकल्पे वैवस्वतमन्वन्तरे कलयुगे प्रथमपादे जम्भोद्भेपे भरतवर्षे भरतखण्डे मेरोर्दक्षिणदिग्भागे कृष्णाकावेर्योर्मध्यदेशे श्रीशैलमहाक्षेत्रे श्रीशैलगर्भे श्रीगंगा पार्वती भ्रमराम्बासमेत श्रीपर्वत श्री स्वजंभू श्रीलिंग चक्रवर्ती श्रीमन्मल्लिकार्जुन महास्वामी देवता दिव्यसन्निधौ अस्मिन् वर्षे वर्तमान व्यवहारिकचान्द्रमानेन शालिवाहनजगे प्रभवादि षट्संवत्सराणां मध्ये स्वस्ति श्री प्लवनाम संवत्सरे दक्षिणाजने वर्षरतौ श्रावणमासे कृष्णपक्षे अमायां शुभदितौ इन्दुवासरे प्रदोषकाले शुभनक्षत्रे शुभयोगे शुभकरणे एवं गुणविशेषणविशिष्टायाम् अस्यां वर्तमानायां शुभदितौ लोककल्याणार्थं श्रीशैलक्षेत्रदिनदिनाभिवृद्ध्यर्थं सर्वे वापी कूपनदीतटाकादिजलाशयेषु जलसमृद्ध्यर्थम् अतिवृष्टि अनावृष्टिनिवारणद्वारा सुवृष्टिसिद्ध्यर्थं समस्तभक्तानां अखण्डशिवज्ञानप्रसादसिद्ध्यर्थं भ्रमराम्बासमेत मल्लिकार्जुनस्वामिदेवता सम्पूर्णकृपाकटाक्षवीक्षणसिद्ध्यर्थं वारे वारे प्रयुक्तकरिष्यमानः इन्दुवासरे रात्रिःकाले श्रीसहस्रदीपार्चनपूजायां करिष्येत्। तथादौ श्रीमहागणपतिपूजां कर्तुं स्थलशुद्ध्यर्थं द्रव्यशुद्ध्यर्थम् आत्मशुद्ध्यर्थं कलशपूजायां करिष्येत्। कलशं गन्धपुष्पाक्षतैरभ्यर्च कलशस्योपरि हस्तं निधाय कलशस्य मुखे रुद्रः कण्ठे विष्णुसमास्ततः मूले तत्रस्थो ब्रह्मा मध्ये माधुगुणाः स्मृताः कुक्षोरुजागरः सर्वे सप्तद्वीपावसुन्धर ऋग्वेदोजयजुर्वेदः सामवेदोयतर्पणः अङ्गैश्चैता सर्वे कलशां वसमाश्रिताः गायत्री चैव सावित्री शान्तिपुष्टिगृहीता आयान्तु देव पूजार्थं दुरदक्षेकारकाः गङ्गे च मुने चैव गोदावरी सरस्वती नर्मदे सिन्धु कावेरी जल यस्मिन् सन्निधिं कुरु। कलशे रुद्रादिदेवता आवाह्य अष्टविधोपचारिः सम्पूज्य तेनोदकेन पूजा द्रव्याणि देवम् आत्मानं च सम्प्रोक्ष्य ॐ असुनीते पुनरस्मासु पुनश्चक्षु प्राणमिह्नो देहि भोगं जोक्पश्येम सूर्यमुच्चरन् ते मनुमते मुनयान स्वस्ति अमृतं वै प्राणः अमृतमापः प्राणः नेपजतास्थानमुपक्वयते स्वामिं सर्वजगन्नाथ यावत्पूजावसानकं तावत्त्वं प्रीतिभावेन बिम्बेऽस्मिन् सन्निधिं कुरु।
स्थिरो भव वरदो भव सुमुखो भव सुप्रसन्नो भव स्थिराराजनं कुरु प्रसीद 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 गणनायक ओम निशुसीध गणपते गणेशुत्वामाहुर्विप्रथमं कवीनां नरुदे त्वत्क्रियते किञ्च नारे महामर्क्यं मघवन् चित्रमर्च श्रीमहागणपतये नमः ध्यायामि आवाहयामि रत्नसिंहासनं समर्पयामि पादयोः पाद्यं समर्पयामि हस्तयोः अर्घ्यं समर्पयामि मुखे आचमनीयं समर्पयामि स्नपयामि आपोषिष्ठामजो भवस्तान ऊर्जे दधातन महेरणाय चक्षसे यो वश्वतमूरसस्तस्य भाजगते हनः उशतीर्व मातरः तस्मारङ्गमामवो यस्य क्षजाय जिन्वद आपो जनयता जनः श्रीमहागणपतये नमः शुद्धोरकस्नानं समर्पयामि स्नानान्तरं शुद्ध आचमनीयं समर्पयामि वस्त्रार्थे अक्षतान् समर्पयामि शिवसूत्रार्थे अक्षतान् समर्पयामि त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धनान् मृत्योरमृक्षे यमामृतात् श्रीमहागणपतये नमः भस्मं धारयामि गन्धद्वारां दुराधर्शानित्यपुष्टाङ्गरीजनीम् ईश्वरीं सर्वभूतानां तामिषोपक्वये श्रियं श्रीगन्धान् धारयामि आजनेते पराजने दुर्वारोहन्त पुष्पनीः प्रदाश्च पुण्डरीकानि समुद्रस्य ग्रहाजिमे अक्षतान् समर्पयामि हरिद्रादि कुङ्कुमं धारयामि पुष्पैः पूजयामि ॐ सुमुखाय नमः ॐ एकदन्ताय नमः ॐ कपिलाय नमः ॐ गजकर्णकाय नमः ॐ लम्बोदराय नमः ॐ विकटाय नमः ॐ विघ्नराजाय नमः ॐ गणाधिपाय नमः ॐ धूमकेतवे नमः ॐ गणाध्यक्षाय नमः ॐ बालचन्द्राय नमः ॐ गजाननाय नमः ॐ वक्रतुण्डाय नमः ॐ शूर्पकर्णाय नमः ॐ हेरम्बाय नमः ॐ स्कन्दपूर्वजाय नमः ॐ सर्वसिद्धिप्रदायकाय नमः श्रीमहागणाधिपतये नमः नानाविधपरिमलपत्रपुष्पाणि समर्पयामि वनस्पतिरसोपेतो गन्धाढ्यो धूपोत्तमः आग्रह्य सर्वदेवानां धूपोऽयं प्रतिगृह्यता श्रीमहागणपतये नमः दिव्यपरिमलधूपमाघ्रापयामि साक्षात् प्रत्यक्षदीपं दर्शयामि धूपदीपान्तरं शुद्धाचमन्यं समर्पयामि नैवेद्यम् हर्दं त्वा सत्येन प्रचिञ्चामि खण्डद्वयनारिकिलशकलान् निवेदयामि मध्ये मध्ये पाणिं समर्पयामि हस्तौ प्रक्षालयामि पादौ प्रक्षालयामि शुद्ध आचमनीयं समर्पयामि पूगीफलैश्च कर्पूरैर्नागवल्लेदलैरिदं मुक्ताचूर्णसमायुक्तं ताम्बूलं प्रतिगृह्यतां श्रीमहागणाधिपतये नमः पूगीफलताम्बूलं समर्पयामि सुवर्णपुष्पदक्षिणां समर्पयामि नीराजनं हिरण्यपात्रं मधोः पूर्णं ददाति मदभ्यो सानीति एकदा ब्रह्मणमुपहरति एकदैव यजमान आयुस्तेजो ददाति श्रीमहागणपतये नमः मङ्गलनीराजनं दर्शयामि अनन्तरम् आचमनं समर्पयामि नमस्करोमि नमः पार्वतीपतये शिव हर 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 महादेव नमो व्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते अस्तु लम्बोदराय एकदन्ताय विघ्नविनाशिने श्रीवरदमूर्तये नमो नमः श्रीमहागणपतये नमः तव पादारविन्दयोः मन्त्रपुष्पाञ्जलिं समर्पयामि मन्त्रहीनं क्रियाहीनं भक्तिहीनं गणाधिपाय यत्पूजितं मया देवा परिपूर्णं तदस्तुते अनेन ध्यानावाहनादि गणपतिपूजया भगवान् सर्वात्मकः महागणपतिः सुप्रियदा सुप्रसन्ना वरदा भवतु उत्तरे शुभकर्मण्यविघ्नमस्तु महागणपतिप्रसादं शिरसा गृह्णामि ॐ शतमानं भवति जितायुः पुरुषश्चरेन्द्रय आयुष्येवेन्द्रये प्रतिष्ठति सहस्रपरमा देवी चितमूला चिताङ्कुरा सर्वगं हरतु मे पापं दुर्वा दुःस्वप्ननाशिनी यज्ञेन यज्ञमजिन्तदेवाः तान् धर्मान् प्रथमान्यासन्नते हनाकं महिमानुसन्ते यत्र पूर्वे साध्यासन्ति देवाः यथास्थानं प्रवेशयामि शोभनार्थे क्षेमार्थे पुनरागमनाय च दीपं प्रज्वल्य ॐ ज्योतिराजाय विद्महे स्वप्रकाशाय धीमहि तन्नो ज्योतिः प्रचोदयात् स्वप्रकाशमहादेवा सर्वां तस्थिमिरापः सबाख्याभ्यन्तरं ज्योतिर्दीपोऽयं प्रतिगृह्यताम् दीपदेवताभ्यो नमः ध्यायामि आवाहयामि आसनं समर्पयामि पादयोः पाद्यं हस्तयोः अर्घ्यं मुखे आचमनीयं
शुद्धोरकस्नानं समर्पयामि, स्नानांतरं शुद्ध आचमन्यं समर्पयामि, वस्त्रार्थे अक्षतां समर्पयामि, शिवसूत्रार्थम् अक्षतां समर्पयामि, दिव्यश्री चंदनं समर्पयामि, हरिद्रादि कुंकुमोक्त सुगंध परिमल द्रव्याणि पूजयामि, पुष्पैः पूजयामि। भवस्य देवस्य पत्ने नमः, शर्वस्य देवस्य पत्ने नमः, ईशानस्य देवस्य पत्ने नमः, पशुपते देवस्य पत्ने नमः, रुद्रस्य देवस्य पत्ने नमः, उग्रस्य देवस्य पत्ने नमः, भीमस्य देवस्य पत्ने नमः, महतो देवस्य पत्ने नमः। नानाविध परिमल पत्र पुष्पाणि बिल्वदलानि समर्पयामि। वनस्पतिरसो वेदो गंधाढ्यो धूपोत्तमः, आग्रे सर्वदेवानां धूपोऽयं प्रतिगृह्यतां, धूपमाग्रापयामि, दीपं दर्शयामि, धूपदीपान्तरुद्धाचमनं समर्पयामि। नैवेद्यम् अवसरार्थं कदलीफलनैवेद्यं निवेदयामि। मध्ये मध्ये पानीं समर्पयामि, पूगीवलदाम्बूलं समर्पयामि, नीराजनम्। ओम् साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठं राज्यं महाराज्यमाधिपत्यं। दीपदेवताभ्यो नमः। मंगलनीराजनं दर्शयामि, अनन्तरं शुद्ध आचमनीयं समर्पयामि। नमस्करोमि। नमः पार्वतीपतये, हर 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 महादेव। ज्योतिराजाय विद्महे स्वप्रकाशाय धीमहि तन्नो दीपप्रचोदयात्। मंत्रपुष्पाञ्जलिं समर्पयामि। अनेन ध्यानावाहनादि दीपपूजय भगवती सर्वात्मकः सर्वं दीपदेवता सुप्रियदा सुप्रसन्ना वरदा भवतु। तदुपरि सहस्रदीपाणि रभ्यर्च प्रज्वल्या प्लुदाल्चे संचरिंचु అట్టి శ్రీపర్వతముచేరి నట్టివాడు, గట్టి పుణ్యంభూ చేసి నట్టివాడు, గంత విడలిపోవు శ్రీగిరి ప్రాంతంభుజేరి మూడడుగుల్మెట్టినంతనే జన్మ కుట్టికె గురు మల్లికార్జున దేవ మహనీయ దర్శన సకల దోషములన్నీ సమసిపోవు పూర్ణచిత్తముతోటి బ్రహ్మాండ వేల్పువు నిర్ణయింప సర్వగుణధామ శ్రీశైల సార్వభౌమ చన్నమల్లేశ శివలింగ శరణు శరణు శివాయ నమః। अनुगत सकलार्थे शैवतंत्रैः समस्तैः प्रकटित शिवभूताद्वैत भावप्रसारे वेददतमस्मिन् वीरशैवा विशिष्टाः पशुपतिमतसारे पंडितश्लाघनीने पशुपति मतसारे పండిత శివాయ ఓం నమః శివాయ శివాయ నమో నమః। శ్రీశైలే మల్లికార్జునం ఉజ్జయిన్యాం మహాకాలం ఓంకారమమలేశ్వరం परैल्यां वैदाकिन्यां भीमशंकरं सेतु बंधेतु रामेशं नागेशं दारुकावने वाराणस्यं त्र्यंबकं गौतमीतटे हिमालये तु केदारं कृष्णेशं च शिवालये। एतानि ज्योतिर्लिंगानि सायन्नरः सप्तजन्मकृतं पापं स्मरणेन विनश्यति स्मरणेन विनश्यति। ॐ नमः शिवाय। नित्यं ध्यायन्ति योगिनः
कामदं मोक्षदं तस्मै ओंकाराय नमो नमः। कुशं वाम भागे नानालंकारध्युत्पं स्फटिकमणिभं पार्वतीशं नमामि। गंगा पार्वती भ्रमरां भासमेत मल्लिकार्जुन स्वामिने नमो नमः। ध्यायामि आवाहयामि रत्नसिंहासनं समर्पयामि। पादयोः पाद्यं समर्पयामि। हस्तयोः अर्घ्यं समर्पयामि। मुखे आचमनं समर्पयामि। शुद्धोरकस्नानम् ओम। यो रुद्र अग्नव्यो अप्सुयवोषधीजु यो रुद्रो विश्वा भुवना विवेच तस्मै रुद्राय नमो अस्तु। एते सहस्रमयुतं पाशा मृत्योर्मर्त्याय हन्तवे। तान् यज्ञस्य माजजा सर्वानवजजामहे। मृचवे स्वाहा मृचवे स्वाहा। प्राणानां ग्रन्थिरजरुद्रो मा विशान्तकः। तेनान्येनाप्यायस्व। नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवोम। अपमृत्युर्नश्यत् आयुर्वर्धताम्। शुद्धोरकस्नानं समर्पयामि। स्नानानन्तरं शुद्ध आचमनीयं समर्पयामि। वस्त्रार्थे अक्षतान् समर्पयामि। त्र्यम्बकं यजामहे सुगन्धिं पुष्टिवर्धनं। उर्वारुकमिव बन्धनान् मृत्योर्मृक्षीयमामृतात्। शुचिर्विभूतिं धारयामि। गन्धद्वारां दुरादृशा नित्यपुष्टाङ्गरीशिनी। ईश्वरीं सर्वभूतानां तामिषोपक्वजे श्रियं। श्रीगन्धान् धारयामि। आजनेते पराजने दुर्वारोहन्त पुष्पनीः। हृदाश्च पुण्डरीकानि समुद्रस्य ग्रहाय मे। अक्षतान् समर्पयामि। अलङ्कणार्थम् आवरणार्थं हरिद्रादिकुङ्कुमचूर्णानि समर्पयामि। त्रिदलं त्रिगुणाकारं त्रिनेत्रं चित्रयाजितं त्रिजन्मपापसंहारं एकभिल्वं शिवार्पणं त्रिशाखैर्भिल्वपत्रैश्चाच्छिद्रैः कोमलैश्शुभैः शिवपूजां करिष्यामि। एकभिल्वं शिवार्पणं दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारं एकबिल्वं शिवार्पणम्। ॐ शिवाय देवाय नमः। भवाय देवाय नमः। शर्वाय देवाय नमः। ईशानाय देवाय नमः। पशुपतेर्देवाय नमः। रुद्राय देवाय नमः। उग्राय देवाय नमः। भीमाय देवाय नमः। महतो देवाय नमः। भवस्य देवस्य पत्ने नमः। शर्वस्य देवस्य पत्ने नमः। ईशानस्य देवस्य पत्ने नमः। पशुपतेर्देवस्य पत्ने नमः। रुद्रस्य देवस्य पत्ने नमः। उग्रस्य देवस्य पत्ने नमः। भीमस्य देवस्य पत्ने नमः। महतो देवस्य पत्ने नमः। निधनपदजय नमः। निधनपदान्तिकाय नमः। ऊर्ध्वाय नमः। ऊर्ध्वलिङ्गाय नमः। हिरण्याय नमः। हिरण्यलिङ्गाय नमः। सुवर्णाय नमः। सुवर्णलिङ्गाय नमः। दिव्याय नमः। दिव्यलिङ्गाय नमः। भवाय नमः। भवलिङ्गाय नमः। शर्वाय नमः। शर्वलिङ्गाय नमः। शिवाय नमः। शिवलिङ्गाय नमः। ज्वराय नमः। ज्वरलिङ्गाय नमः। आत्माय नमः। आत्मलिङ्गाय नमः। परमाय नमः। परमलिङ्गाय नमः। श्री भ्रमरां भासमेत मल्लिकार्जुन स्वामिने नमो नमः। नानाविध परिमलपत्र पुष्पाणि बिल्वदलानि समर्पयामि। धूपं वनस्पतिरसोपेतो गन्धाढ्यो धूपोत्तमः। आग्रह्य सर्वदेवानां धूपोऽयं प्रतिगृह्यतां। दिव्यपरिमलधूपमाघ्रापयामि। ॐ हिरण्यपात्रं मधो पूर्णं ददाति मदव्यसानीति। एकदा ब्रह्मण उपहरति एकदैव यजमानायुस्तेजो ददाति। साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्टं राज्यं महाराज्यमाधिपत्यं। गङ्गापार्वते भ्रमराम्बासमेत मल्लिकार्जुन महास्वामिने नमः। तपपादारविन्दयो कर्पूरमङ्गलमहानन्दनीराजनं दर्शयामि। नीराजानन्तरं शुद्धाचमनं समर्पयामि। हर नमः पार्वतीपतये। हर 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 महादेव। मन्त्रपुष्पं सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नाथ भवे भव स्वमां भवद्भवाय नमः। वामदेवाय नमो। ज्येष्ठाय नमः। श्रेष्ठाय नमो। रुद्राय नमः। कालाय नमः। कलविकरणाय नमो। बलविकरणाय नमो। बलाय नमो। बलप्रमथनाय नमः। सर्वभूतदमनाय नमो। मनोन्मनाय नमः।
घोरेभ्यो तघोरेभ्यो घोर घोरधरेभ्य सर्वेभ्य सर्वजर्वेभ्यो नमस्ते अस्तु रुद्ररूपेभ्य तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्र प्रचोदयात्। ईशानः सर्वविद्यानां ईश्वरः सर्वभूतानां ब्रह्माधिपतिर्ब्रह्मणोऽधिपतिर्ब्रह्मा शिवो मे अस्तु सदाशिवो। गंगा पार्वती भ्रमरां भासमीत श्रीपर्वत श्री स्वयंभू श्रीलिंगचक्रवर्त श्रीमन्मल्लिकार्जुन महास्वामिने नमो नमः। तव पादारविन्दयोः वेदोक्तमन्त्रपुष्पाञ्जलिं समर्पयामि। आत्मप्रदक्षिणनमस्कारान् समर्पयामि। यस्य स्मृत्याजना मुक्त्यादप पूजा क्रियादिशो नूनं सम्पूर्णतां याति सद्यो वन्दिताजपं मन्त्रहीनं क्रियाहीनं भक्तहीनं परमेश्वर यत्पूजितमया देवा परिपूर्णं ततसुदेन ध्यानावाहनादि वारे वारे प्रयुक्तकृष्यमानः सहस्रदीपार्चन पूजय भगवान् सर्वात्मकः सर्वं श्रीभ्रमराम्बासमेत मल्लिकार्जुन महास्वामी देवतार्पणमस्तु। आशुषी वदेयुः। ओम सविता पश्चातात् सविता पुरस्तात् सविदोत्तरातात् सविता धरातात् सविता नस्वतु सर्वदातिं सविदानो रासदा दीर्घमायुः। शतमानं भवति शतायुः पुरुषस्य चेन्द्रय आयुश्चैवेन्द्रये प्रतिष्ठति। भ्रमराम्बासमेत मल्लिकार्जुनस्वामी देवता सम्पूर्ण कृपाशीर्वाद फलसिद्धिरस्तु। आयुरारोग्यैश्वर्याभिवृद्धिरस्तु। धन कनक वस्तुवाहनादि समृद्धिरस्तु। अखंड शिव ज्ञान प्रसाद सिद्धिरस्तु। लोका समस्त सुखिनो भवन्तु। समस्त सन्मंगलानि भवन्तु। श्रीशैललिंगं शिरसा नमामि। श्रीशैललिंगं मनसा स्मरामि। श्रीमद् अखिलांड कोटि ब्रह्मांड नायकस्य देवदेवोत्तम देवता सार्वभौमस्य आदिमध्यांतरहितस्य सृष्टिस्थितिलयतिरोधान अनुग्रहसन्धानकारणस्य श्रीमत्श्रीशैलक्षेत्रनिवासस्य इच्छाशक्तिज्ञानशक्तिक्रियाशक्तिस्वरूपिणी श्रीभ्रमराम्बासहित मल्लिकार्जुनदेवस्य छत्रमाच्छादयामि चामराभ्यां वीजयामि। देवदेव्याः अनन्तभोगो अस्तु। हर नमः पार्वतीपतये। हर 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 महादेव। శ్రీశైల పరోక్ష సేవ భక్తుల సౌకర్యార్థం శ్రీశైల దేవస్థానం ఆర్జిత సేవలను పరోక్షంగా నిర్వహించే విధానాన్ని ప్రవేశపెట్టింది. శ్రీశైల క్షేత్రానికి స్వయంగా విచ్చేయలేని భక్తులు ఆన్లైన్ ద్వారా సేవా రుసుమును చెల్లించి గణపతి హోమం, రుద్ర హోమం, చండీ హోమం, మృత్యుంజయ హోమం, సుబ్రహ్మణ్యేశ్వర కళ్యాణం, శ్రీ భ్రమరాంబ మల్లికార్జున స్వామి వార్ల కళ్యాణం లాంటి సేవలను వారి గోత్ర నామాదులతో జరిపించుకోవచ్చు. ఈ ఆర్జిత సేవలలో భక్తులు ఒక్కొక్క పూజకు 1116లను సేవా రుసుముగా చెల్లించి ఏ సేవనైనా చేయించుకోవచ్చు. క్యూఆర్ కోడును ఉపయోగించి గూగుల్ పే, ఫోన్ పే, బిహెచ్ఐఎం, పేటిఎంల ద్వారా సేవా రుసుమును చెల్లించవచ్చు. సేవాకర్తలు వారి పేరున జరిగే సేవను యూట్యూబ్ ద్వారా వీక్షించే అవకాశాన్ని కూడా దేవస్థానం కల్పించింది. ఇతర వివరములకు దేవస్థానం కాల్ సెంటర్ ఫోన్ నంబర్లు 8333901351, 01352, 01353, 01354, 01356లను సంప్రదించవచ్చును.